पञ्चमुखे हनुमते नमः। पञ्चवक्त्रं महाभीमं त्रिनेत्रं च महाबलम् सिंहिका गर्भसम्भूतं हनुमन्तं नमाम्यहम्। ॐ हनुमते रक्ष रक्ष सर्वतो माम्। ॐ हनुमते रक्ष रक्ष सर्वतो माम्। पूर्वे हनुमान् कपिमुखधारी रक्षतु माम्। दक्षिणे नारसिंहवपुर्मां सदा पातु। पश्चिमे गरुडरूपवान् रक्षतु। उत्तरदिशि वराहरूप सदा रक्षतु माम्। पूर्वे हयग्रीव विग्रह पातु मे। अञ्जनी गर्भसम्भूत मारुतात्मजमुत्तमम् श्रीरामप्रियं भक्तं वन्दे लङ्काभयङ्करम्। पञ्चमुखं धरं देवं हनुमन्तं नमाम्यहम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम्। दक्षिणे नारसिंहं च भयनाशं सदा स्मरे। पश्चिमे गरुडं वक्त्रं वक्रतुण्डं महाबलम्। उत्तरं तु वराहं च कामरूपं महाबलम्। पूर्वं हयग्रीवमुखं शङ्खचक्रगदाधरम्। एवं पञ्चमुखं रूपं हनुमन्तं महाबलम्। यो स्मरेत् प्रातरुत्थाय सर्वशत्रुभयं हरे। नाशयेत् दुःस्वप्नशुभं दुष्टग्रहसमुद्भवम्। अभिचाराणि सर्वाणि मन्त्रतन्त्राणि भूतले। सापराद्धं न मुञ्चेत्तु पञ्चवक्त्रं हनुमतम्। यं यं चिन्तयते कामं तं तं प्राप्नोत्यसंशयम्। ॐ